इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका वन्दना कश्यपः। आदौ मुख्यवार्ताः। विदेशमन्त्री एस जयशंकर अवदत् यत् भयोत्पादनस्य विरुद्धं स्वसंरक्षणस्य अधिकारः भारतस्य अस्ति। भारतं कथं स्वरक्षणम् आचरेत् इति निर्देशः कुतश्चिदपि न सहिष्यतेति निर्वाचन आयोगेन 2010-तमवर्षात् परं पश्चिमवंग प्रशासनेन प्रदत्तानि अन्य अनुसूचितवर्ग प्रमाणपत्राणि निरस्तीकृतानि। इलेक्ट्रॉनिक्स यन्त्रांश निर्माण योजनायाः तृतीयभागस्य अन्तर्गतं 1,40 कोटितोप्यधिक रूप्यकाणां 22 परियोजना केन्द्रेण अनुमोदिता। मुम्बई अहमदाबाद बुलेट रेल परियोजना सफलतया कीर्तिमानम् अवाप्नोत्। अपि च भारतीय ऋतुविज्ञान विभागेन अद्य दिल्ली, हरियाणा, पंजाब, ओडिशा, राजस्थान, चण्डीगढ़ इत्येतेषु प्रदेशेषु च निहारच्छादनं भविष्यतीति अनुमानितम्। अथ वार्ताः विस्तरेण। विदेशमन्त्री एस जयशंकर अवदत् यत् भयोत्पादनस्य विरुद्धः स्वसंरक्षणस्य अधिकारः भारतस्य अस्ति। भारतं कथं स्वसंरक्षणम् आचरेत् इति निर्देशः कुतश्चिदपि न सहिष्यतेति चेन्नई नगरे IIT मद्रास टेक्नो एंटरटेनमेंट उत्सवः शास्त्र 26+2000 इत्यस्य उद्घाटने भाषमाणः सः अवदत् यत् भारतं स्वस्य सुरक्षायै यत् आवश्यकं तत् करिष्यति इति। समीपस्थ देशस्य नीतिं कथयन् विदेशकार्यमन्त्री अवदत् यत् शत्रुप्रतिवेशिनां भयोत्पादनस्य विरुद्धं स्वसंरक्षणस्य अधिकारः भारतस्य अस्ति इति। सः अवदत् यत् निरन्तरं भयोत्पादनं सौहार्द्रं न्यूनं करोति, जलविभाजनं व्यवस्थां च निष्प्रभावयति। निर्वाचन आयोगेन निर्देशः प्रख्यापितः यत् 2010-तमवर्षात् परं पश्चिमवंग प्रशासनेन प्रदत्तानि अन्य अनुसूचितवर्ग प्रमाणपत्राणि विशेषगहन पुनरीक्षण सम्बद्ध निर्वाचन सूच्याम् अभियोगानाम् आक्षेपानां च निराकरणकाले वैद्य परिचयपत्राणि न मन्यतेति। पदक्षेपोऽयं गतवर्षे डिसेम्बर मासस्य 24 दिनाङ्के कलकत्ता नगरस्य उच्च न्यायालयस्य तस्य आदेशस्य अनन्तरम् आगतम् अस्ति यत् यत्र 10-2000तमवर्षात् 24-2000तमवर्ष पर्यन्त प्रदत्तानां 13,100 समुदायानाम् अन्य अनुसूचितवर्ग प्रमाणपत्राणां वैधानिक वैधतायाः अपूर्णतायाः कारणात् निरस्तीकरणम् अभवत्। निर्वाचन आयोगः स्पष्टम् अकरोत् यत् अन्य अनुसूचितवर्ग समुदायस्य जनाः योग्याः मतदातारः सन्ति, परन्तु 10-2000तमवर्षात् परं तेषां प्रमाणपत्राणि निर्वाचन सम्बद्ध विषयेषु परिचयपत्ररूपेण अथवा समुदायवर्गस्य प्रमाणरूपेण उपयोक्तुं न शक्यतेति। इलेक्ट्रॉनिक यन्त्रांश निर्माण योजनायाः तृतीयभागस्य अन्तर्गतं 22 नूतन प्रस्तावः केन्द्रेण अनुमोदितम्, यस्मिन् 63,841 कोटिरूप्यकाणां परिकल्पितः निवेशः अन्तर्भवति। एतेषु अनुमोदनेषु मोबाइल निर्माणं, दूरसञ्चार, उपभोक्तृ इलेक्ट्रॉनिक्स, व्यूहात्मक इलेक्ट्रॉनिक्स, ऑटोमेटिव, IT हार्डवेयर इत्यादीनां 11 लक्ष खण्ड उत्पादानां निर्माणम् अन्तर्भवति। एतानि परियोजनानि 58,200,000 कोटिरूप्यकाणाम् उत्पादनं जनयितुं प्रायः 34,000 प्रत्यक्ष कार्यस्थानानि जनयितुं च अपेक्षते। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन AIR चल दूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। रेलमन्त्री अश्विनी वैष्णवः अद्य अवोचयत् यत् मुम्बई अहमदाबाद बुलेट रेल परियोजना महाराष्ट्रस्य पालघर नगरे विरार बोयसर नगरयोः मध्ये प्रायः 1.5
5 किलोमीटर परिमिते द टनेल इत्यस्य सफलतया प्रमुखं लक्ष्यम् अवाप्नोत्। महाराष्ट्रस्य पालघर नगरे हाई स्पीड टनेल ब्रेक थ्रू कार्यक्रमम् आभासीय माध्यमेन सम्बोधयन् श्री वैष्णवः अवदत् यत् अस्याः परियोजनायाम् आहत्य 7 पर्वतसुरङ्गाः, 1 समुद्रः सुरङ्गः च वर्तते। सः अवदत् यत् एतत् महाराष्ट्रस्य द्वितीयं पर्वतीय सुरङ्गमार्गम् अस्तीति। आज बुलेट ट्रेन के प्रोजेक्ट में बहुत बड़ा एक माइलस्टोन अचीव हुआ है, माउंटेन टनल 5 का ब्रेक थ्रू। टोटल बुलेट ट्रेन प्रोजेक्ट में 7 टनल्स हैं, माउंटेन टनल्स, और 1 अंडर सी टनल। ओवरऑल इसमें 12 स्टेशन हैं, 3 डिपोज बने हुए हैं। ये एक टेक्नोलॉजिकल बहुत बड़ा अचीवमेंट है जो समझने के लिए आप सबको जरूरी होगा। मन्त्री अवोचयत् यत् अगस्त मासस्य 15 दिनाङ्क यावत् भारतस्य प्रथमं बुलेट रेलयानं निर्मितं भविष्यति। भारतीय ऋतुविज्ञान विभागेन अद्य दिल्ली, हरियाणा, पञ्जाब, ओडिशा, राजस्थान, चण्डीगढ़ इत्येतेषु प्रदेशेषु च निहारच्छादनं भविष्यतीति अनुमानितम्। बिहार, हिमाचल प्रदेशः, जम्मू कश्मीर, लद्दाखः, गिल्गित् बाल्टिस्तान, मुजफ्फराबाद इत्येतेषु प्रदेशेषु अग्रिमेषु 3 दिनेषु निहारच्छादनस्य पूर्वानुमानम् अपि भारत ऋतुविज्ञान विभागेन प्रकटितम्। अस्य मासस्य 6 दिनाङ्कपर्यन्त उत्तरप्रदेशे, उत्तराखण्डे, पश्चिमवङ्गदेशे, सिक्किमराज्ये, उत्तरपूर्वराज्येषु च एतादृशी एव स्थितिः प्रवर्तते। अत्रान्तरे तमिलनाडु, पुदुचेरी, करैकल इत्येतेषु प्रदेशेषु मेघस्फोटस्य च पूर्वानुमानं कृतमस्ति। एतत् अतिरिच्य दिल्ली एनसीआर मध्ये वायुगुणवत्ता निकृष्टवर्गे एव अस्ति। ताइवान राष्ट्रपतिः लाई चिंगते उक्तवान् यत् ताइवान स्वस्य सार्वभौमत्वस्य रक्षणे राष्ट्रिय रक्षाशक्तेः वर्धने दृढसङ्कल्पितः अस्ति। चीनदेशस्य वर्धमान विस्तारनीतिम् उद्दिश्य एव मुक्तम्। बीजिंग शासनात् ताइवानस्य समीपे सैनिकाभ्यासेषु क्षेपणास्त्राणि प्रक्षिप्तानि। राष्ट्रपतिः अवदत् यत् अन्ताराष्ट्रिय समुदायः पश्यति यत् ताइवानीयजनाः आत्मरक्षणे कियत् धैर्यं सङ्कल्पं च धारयन्तीति। सः उक्तवान् यत् राष्ट्रपतिरूपेण मम स्थितिः सदा स्पष्टा अस्ति। राष्ट्रस्य सार्वभौमत्व दृढतया रक्षितव्यं, राष्ट्रियरक्षा तत् सुदृढी कर्तव्या इति तस्य अभिप्रायः आसीत् यत् 2026 संवत्सरः ताइवान देशस्य कृते निर्णायकः भविष्यति। अतः दुष्ट परिस्थितेः कृते पूर्वतया योजना कर्तव्या, उत्तमफलस्य आशा तु स्थापनीया इति। अनन्तरम् अमेरिका विदेश विभागेन उक्तं यत् चीनदेशस्य ताइवानस्य समीपे तथा अन्येषु क्षेत्रेषु सैनिकक्रियाः आवश्यकतया तन्यतां वर्धयन्ति। बीजिंग शासनं सैनिकाभ्यासं त्वरितं निरोधनीयम् इत्यपि अकथयत्। भारतीय अन्ताराष्ट्रिय यूनां नौकायान रेगाट क्रीडा 26-2000 वर्षे आधिकारिकरीत्या 4 दिनाङ्कात् जनवरी मास 10 दिनाङ्कपर्यन्त चेन्नई जलान्तर्गामिनी इत्यत्र भविष्यति। ह्यः चेन्नई नगरे प्रतिस्पर्धा आरम्भः अभवत्। एषः भारतस्य दीर्घतमः सुसङ्गतः च अन्ताराष्ट्रिय न्यूना नौकायान रेगाटा क्रीडा अस्ति। प्रियाः श्रोतारः, संस्कृत जगता सम्बद्धैः विभिन्नैः क्रियाकलापैः सम्मलितस्य संस्कृत साप्ताहिकीति विशिष्ट कार्यक्रमस्य प्रसारणम् आकाशवाण्याः FM गोल्ड प्रवाहिकात् रविवासरे मध्याह्ने 20:01 भविष्यति। कृपया शृण्वन्तु। विदेशमन्त्री एस जयशंकर अवदत् यत् भयोत्पादनस्य विरुद्धं स्वसंरक्षणस्य अधिकारः भारतस्य अस्ति। भारतं कथं स्वसंरक्षणम् आचरेत् इति निर्देशः कुतश्चिदपि न सहिष्यते इति। निर्वाचन आयोगेन 10-2000 वर्षात् परं पश्चिमबंग प्रशासनेन प्रदत्तानि अन्य अनुसूचितवर्ग प्रमाणपत्राणि निरस्तीकृतानि। मुम्बई अहमदाबाद बुलेट रेल परियोजना सफलतया कीर्तिमानम् अवाप्नोत् इति वार्ताः।